वरदे ज्ञानरूपिणी ध्यानं विदेहि भद्रं ते मह्यं सिद्धिर्भविष्यति। शारदायै नमस्तुभ्यं वरदे ज्ञानरूपिणी ध्यानं विदेहि भद्रं ते मह्यं सिद्धिर्भविष्यति। शारदायै नमस्तुभ्यं वरदे ज्ञानरूपिणी ध्यानं विदेहि भद्रं ते मह्यं सिद्धिर्भविष्यति। शारदायै नमस्तुभ्यं वरदे ज्ञानरूपिणी ध्यानं विदेहि भद्रं ते मह्यं सिद्धिर्भविष्यति। शारदायै नमस्तुभ्यं वरदे ज्ञानरूपिणी ध्यानं विदेहि भद्रं ते मह्यं सिद्धिर्भविष्यति। शारदायै नमस्तुभ्यं वरदे ज्ञानरूपिणी ध्यानं विदेहि भद्रं ते मह्यं सिद्धिर्भविष्यति। शारदायै नमस्तुभ्यं वरदे ज्ञानरूपिणी ध्यानं विदेहि भद्रं ते मह्यं सिद्धिर्भविष्यति। शारदायै नमस्तुभ्यं वरदे ज्ञानरूपिणी ध्यानं विदेहि भद्रं ते मह्यं सिद्धिर्भविष्यति। शारदायै नमस्तुभ्यं वरदे ज्ञानरूपिणी ध्यानं विदेहि भद्रं ते मह्यं सिद्धिर्भविष्यति। शारदायै नमस्तुभ्यं वरदे ज्ञानरूपिणी ध्यानं विदेहि भद्रं ते मह्यं सिद्धिर्भविष्यति। शारदायै नमस्तुभ्यं वरदे ज्ञानरूपिणी ध्यानं विदेहि भद्रं ते मह्यं सिद्धिर्भविष्यति। शारदायै नमस्तुभ्यं वरदे ज्ञानरूपिणी ध्यानं विदेहि भद्रं ते मह्यं सिद्धिर्भविष्यति। शारदायै नमस्तुभ्यं वरदे ज्ञानरूपिणी ध्यानं विदेहि भद्रं ते मह्यं सिद्धिर्भविष्यति। शारदायै नमस्तुभ्यं वरदे ज्ञानरूपिणी ध्यानं विदेहि भद्रं ते मह्यं सिद्धिर्भविष्यति। शारदायै नमस्तुभ्यं वरदे ज्ञानरूपिणी ध्यानं विदेहि भद्रं ते मह्यं सिद्धिर्भविष्यति। शारदायै नमस्तुभ्यं वरदे ज्ञानरूपिणी ध्यानं विदेहि भद्रं ते मह्यं सिद्धिर्भविष्यति। शारदायै नमस्तुभ्यं वरदे ज्ञानरूपिणी ध्यानं विदेहि भद्रं ते मह्यं सिद्धिर्भविष्यति। शारदायै नमस्तुभ्यं वरदे ज्ञानरूपिणी ध्यानं विदेहि भद्रं ते मह्यं सिद्धिर्भविष्यति। शारदायै नमस्तुभ्यं वरदे ज्ञानरूपिणी ध्यानं विदेहि भद्रं ते मह्यं सिद्धिर्भविष्यति। शारदायै नमस्तुभ्यं वरदे ज्ञानरूपिणी ध्यानं विदेहि भद्रं ते मह्यं सिद्धिर्भविष्यति। शारदायै नमस्तुभ्यं वरदे ज्ञानरूपिणी
नमस्तुभ्यं वरदे ज्ञानरूपिणी ध्यानं मे देहि भद्रं ते मह्यं सिद्धिर्भविष्यति शारदायै नमस्तुभ्यं वरदे ज्ञानरूपिणी ध्यानं मे देहि भद्रं ते मह्यं सिद्धिर्भविष्यति शारदायै नमस्तुभ्यं वरदे ज्ञानरूपिणी ध्यानं मे देहि भद्रं ते मह्यं सिद्धिर्भविष्यति शारदायै नमस्तुभ्यं वरदे ज्ञानरूपिणी ध्यानं मे देहि भद्रं ते मह्यं सिद्धिर्भविष्यति शारदायै नमस्तुभ्यं वरदे ज्ञानरूपिणी ध्यानं मे देहि भद्रं ते मह्यं सिद्धिर्भविष्यति शारदायै नमस्तुभ्यं वरदे ज्ञानरूपिणी ध्यानं मे देहि भद्रं ते मह्यं सिद्धिर्भविष्यति शारदायै नमस्तुभ्यं वरदे ज्ञानरूपिणी ध्यानं मे देहि भद्रं ते मह्यं सिद्धिर्भविष्यति शारदायै नमस्तुभ्यं वरदे ज्ञानरूपिणी ध्यानं मे देहि भद्रं ते मह्यं सिद्धिर्भविष्यति शारदायै नमस्तुभ्यं वरदे ज्ञानरूपिणी ध्यानं मे देहि भद्रं ते मह्यं सिद्धिर्भविष्यति शारदायै नमस्तुभ्यं वरदे ज्ञानरूपिणी ध्यानं मे देहि भद्रं ते मह्यं सिद्धिर्भविष्यति शारदायै नमस्तुभ्यं वरदे ज्ञानरूपिणी ध्यानं मे देहि भद्रं ते मह्यं सिद्धिर्भविष्यति शारदायै नमस्तुभ्यं वरदे ज्ञानरूपिणी ध्यानं मे देहि भद्रं ते मह्यं सिद्धिर्भविष्यति शारदायै नमस्तुभ्यं वरदे ज्ञानरूपिणी ध्यानं मे देहि भद्रं ते मह्यं सिद्धिर्भविष्यति शारदायै नमस्तुभ्यं